ॐ श्रीगणेशाय नमः। ॐ श्रीगुरवे नमः। ॐ श्रीसरस्वत्यै नमः। ॐ नमो भगवते वासुदेवाय। ॐ श्रीकृष्णाय परब्रह्मणे नमः। अथ श्रीमन्नारायणीयम् अथ अष्टदशं दशकं सृष्टिप्रकारवर्णनं च। एवं तावत् प्राकृतप्रक्षयान्ते ब्राह्मे कल्पे ह्यादिमे लब्धजन्म ब्रह्मा भूयस्त्वत्त एवाप्यवेदान् सृष्टिं चक्रे पूर्वकल्पोपमानाम्। सोऽयं चतुर्युगसहस्रमितान्यहानि तावन्मिताश्चरजनिर्बहुशो निनाय निद्रात्यसौ त्वयि समं स्वसृष्टैः नैमित्तिकप्रलयमाहुरतोऽस्य रात्रिम् अस्मादृशां पुनरहर्मुखकृत्यतुल्यां सृष्टिं करोत्यनुदिनं स भवत्प्रसादात् प्राग्ब्राह्मकल्पजनुषाञ्च परायुषान्तु सुप्तप्रबोधनसमास्ति तदापि सृष्टिः पञ्चाशदब्दमधुना स्ववयोर्धरूपम् एकं परार्धमतिवृत्य हि वर्ततेऽसौ तत्रात्यरात्रिजनितान् कथयामि भूमन् पश्चादिनावतरणे च भवद्विलासान् दिनावसानेऽथ सरोजयोनिः सुषुप्तिकामस्त्वयि सन्निलिल्ये जगन्ति च त्वजठरं समीयुः तदेदमे कार्णवमास विश्वम् तवैव वेशे फणिराजिशेषे जलैकशेषे भुवने स्म शेषे आनन्दसान्द्रानुभवस्वरूपः स्वयोगनिद्रा परिमुद्रितात्मा कालाख्यशक्तिं प्रलयावसाने प्राबोधयेत्यादिशताकिलादौ त्वया प्रसुप्तं परिसुप्तशक्तिव्रजेन तत्राखिल जीवधाम्ना चतुर्युगाणां च सहस्रमेवं त्वयि प्रसुप्ते पुनरद्वितीये कालाख्यशक्तिः प्रथमप्रबुद्धा प्राबोधयत्वां किल विश्वनाथ विबुध्य च त्वं जलगर्भशायिन् विलोक्य लोकानखिलान्न प्रलीनान् तेष्वेव सूक्ष्मात्मतया निजातस्त्रितेषु विश्वेषु ददाथ दृष्टिम् ततस्त्वदीया दयिनाभिरन्ध्रात् उदञ्चितं किञ्चन दिव्यपद्मं निलीननिःशेषपदार्थमाला संक्षेपरूपं मुकुलायमानम् तदेतदम्भोरुहकुड्मलन्ते कलेबरात्तोयपथे प्ररूढम् बहिर्निरीतं परितस्फुरद्भिः स्वधामभिर्धान्त्वमलन्यकृन्तत् सम्फुल्लपत्रे नितरा विचित्रे तस्मिन् भवद् वीर्यधृते सरोजे सपद्मजन्मा विधिराविरासीत् स्वयं प्रबुद्धाखिल वेदराशिः अस्मिन् परात्मन्ननुपाद्मकल्पे त्वमित्थमुत्थापितपद्मयोनिः अनन्तभूमा मम रोगराशिं निरुन्धि वातालयवास विष्णो इति श्रीमन्नारायणीये प्रलयवर्णनं जगत्सृष्टिप्रकारवर्णनं चेति
अष्टमं दशकं समाप्तं। नारायणाखिलगुरो भगवन्नमस्ते। नारायणाखिलगुरो भगवन्नमस्ते। अथ नवमं दशकं जगत्सृष्टिवर्णनम्। सितः स कमलोद्भवस्तव हि नाभिपङ्केरुहे। कुतस्विदिदमम्बुधा उदितमित्यनालोकयन्। तदीक्षणकुतूहलात् प्रतिदिशौ विवृत्ताननः। चतुर्वदनतामगादिकसदष्टदृष्ट्यम्बुजाम्। महार्णवविघूर्णितं कमलमेव तत्केवलं विलोक्य तदुपाश्रयन्तव तनुन्तु नालोकयन्। क एष कमलोदरे महति निस्सहायो ह्यहं। कुतस्विदिदमम्बुजं समजनीति चिन्तामगात्। अमुष्य हि सरोरुहः किमपि कारणं सम्भवेत् इति स्म कृतनिश्चयः स खलु नालरन्ध्राध्वना। स योगबलविद्यया समवरूढवान् प्रौढधीः। त्वदीयमतिमोहनं न तु कलेबरं दृष्टवान्। ततः सकलनालिका विवर मार्गगोमार्ग ततः सकलनालिका विवरमार्गगोमार्गयन्। प्रयस्य शतवत्सरं किमपि नैव सन्दृष्टवान्। निवृत्य कमलोदरे सुखनिषण्ण एकाग्रधीः। समाधिबलमादधे भवदनुग्रहैकाग्रही। शतेन परिवत्सरे दृढसमाधिबन्धो लसत्प्रबोध विशदीकृतः स खलु पद्मिनीसम्भवां वः। अदृष्टचरमद्भुतं तव हि रूपमन्तर्दृशा। व्यचष्टपरितुष्टधीर्भुजगभोग भागाश्रयम्। मकुटोल्लसत्कटकहारकेयूरयुङ्मणिस्फुरति मेखलं सुपरिवीतपीताम्बरम्। कलाय कुसुमप्रभङ्गलतलोल्लसत्कौस्तुभम्। वपुस्तदयि भावये कमलजन्मने दर्शितम्। वैभव श्रीपते हरे जय जय प्रभो पदमुपैषि दृष्ट्यादृशोः। कुरुष्व धियमाशु मे भुवननिर्मितौ कर्मठाम्। इति द्रुहिणवर्णितस्वगुणबंहि मां पाहि माम्। लभस्व भवनत्रयी रचनदक्षतां मक्षताम्। गृहाणमदनुग्रहं कुरु तपश्च भूयो विधे। भवद्वखिलसाधनी मयि च भक्तिरत्युत्कटेत्। युदीर्यद्गिरमादधामुदितचेतसौ वेदसम्। शतं कृततपास्ततः स खलु दिव्य संवत्सरान्। अवाप्य च तपोबलं मतिबलं च पूर्वाधिकम्। उदीक्ष्य किल कम्पितं पयसि पङ्कजौ वायुना। भवद्बलविजृम्भितः पवनपाथसी पीतवान्। तथैव कृपया पुनः सरसि तेनैव सह। प्रकल्प्य भुवनत्रयीं प्रववृते प्रजानिर्मितौ। तथाविध कृपाभरे गुरुमरुत्पुराधीश्वर। त्वमाशु परिपाहि मां गुरुदयोर्षितैरीक्षितैः। इति श्रीमन्नारायणीये जगत्सृष्टिवर्णनं नाम नवमं दशकं समाप्तं। नारायणाखिलगुरो भगवन्नमस्ते। नारायणाखिलगुरो भगवन्नमस्ते। अथ दशमं दशकं
सृष्टिवैविध्यवर्णनम् वैकुण्ठवर्धितबलोत्थ भवत्प्रसादात् अम्भोजयोनिरसृजत् किल जीवदेहान् स्थास्नूनि भूरुह मयानि तथा तिरश्चाम् जातिं मनुष्यनिवहानपि देवभेदान् मिथ्याग्रहास्मि मतिरागविकोपभीतिः अज्ञानवृत्तिमिति पञ्चविधां सृष्ट्वा उद्दामतामसपदार्थविधूनदूनः तेने त्वदीयचरणस्मरणौ विशुद्ध्यै तावत् ससर्ज मनसा सनकं सनन्दं भूयः सनातनमुनिं च सनत्कुमारम् ते सृष्टिकर्मणि तु तेन नियुज्यमाना त्वत्पादभक्तिरसिका जगृहुर्नवाणी तावत् प्रकोपमुदितं प्रतिरुन्धतोऽस्य भ्रूमध्यतो जनि मृडो भवदेकदेशः नामानि मे कुरु पदानि चहाविरिञ्चेत् यादौ रुरोद किल तेन स रुद्रनामा एकादशाव्ययतया च विभिन्नरूपं रुद्रौ विधाय दयिता वनिताश्च दत्त्वा तावत्यदत्त च पदानि भवत्प्रणुन्नः प्राह प्रजा विरचनाय च सादरन्तम् रुद्राभिषिष्टभयदाकृतिरुद्रसङ्घ भुवनत्रय भीतचेताः मा प्रजा सृज तपश्चर मङ्गलायेत्याचष्टतं कमलभूद्भव दीरितात्मा तस्याथ सर्गरसिकस्य मरीचिरत्रिः तत्राङ्गिरः क्रतुमुनिः पुलहः पुलस्त्यः अङ्गादजायत भृगुश्च वसिष्ठदक्षौ श्रीनारदश्च भगवन् भवदङ्घ्रिदासः धर्मादिकानभिसृजन्नथ कर्दमञ्च वाणी विधाय विधिरङ्गजसङ्कुलोऽभूत् त्वद्बोधितैः सनकदक्षमुखैस्तनूजैः उद्बोधितश्च विररामतमो विमुञ्चन् वेदान् पुराणनिवहानपि सर्वविद्याः कुर्वन्निजानन गणाश्चतुराननोऽसौ पुत्रेषु तेषु विनिधाय सर्गवृद्धिम् अप्राप्नुवंस्तव पदाम्बुजमाश्रितोऽभूत् जानन्नुपायमथ देहमजो विभज्य स्त्रीपुंसभावमभजन्मनु तद्वधूभ्याम् ताभ्यां च मानुषकुलानि विवर्धयंस्त्वं गोविन्दमरुत्पुरेश निरुन्धिरोगान् इति श्रीमन्नारायणीये सृष्टिवैविध्यवर्णनं नाम दशमं दशकं समाप्तम् नारायणाखिलगुरो भगवन्नमस्ते नारायणाखिलगुरो भगवन्नमस्ते अथ एकादशं दशकम् सनकादीनां वैकुण्ठप्रवेशवर्णनं जयविजयशापवर्णनं हिरण्यकशिपु हिरण्याक्षोत्पत्तिवर्णनं च क्रमेण सर्गे परिवर्धमाने कदापि दिव्यासनकादयस्ते भवद्विलोकाय विकुण्ठलोकं प्रपेदिरे मारुतमन्दिरेश मनोज्ञनैः श्रेयसकाननाद्यैः अनेकवापि मणिमन्दिरैश्च अनोपमन्तं भवतो निकेतं मुनीश्वराः
प्रापुरतीतकक्ष्याः भवद्दिदृक्षून् भवनौ विविक्षून् द्वास्थौ जयस्तान् विजयोऽप्यरुन्धाम् तेषाञ्च चित्ते पदमापकोपः सर्वं भवत्प्रेरणयैव भूमन् वैकुण्ठलोकान्नुचितप्रचेष्टौ कष्टौ युवान् दैत्यगतिं भजेतम् इति प्रशप्तौ भवदाश्रयौ तौ हरिस्मृतिर्नोस्त्विति नेमतुस्तान् तदेतदाज्ञाय भवानवाप्तः सहैव लक्ष्म्या बहिरम्बुजाक्ष खगेश्वरां बाहु आनन्दयंस्तान्नभिराममूर्त्या प्रसाद्य गीर्भिस्तुवतो मुनीन्द्रान् अनन्यनाथावथ पार्षदौ तौ संरम्भयोगेन भवैस्त्रिभिर्माम् उपेतमित्यातकृपान्यगादीः त्वदीयभृत्यावथ काशपातौ सुरारिवीरावुदितौ द्वितौ द्वौ सन्ध्यासमुत्पादनकष्टचेष्टौ यमौ च लोकस्य यमानि विवान्यौ हिरण्यपूर्वः कशिपः किलैकः परो हिरण्याक्ष इति प्रतीतः उभौ भवन्नाथमशेषलोकं रुषान्यरुन्धान्निजवासनान्धौ तयोर्हिरण्याक्षमहासुरेन्द्रः रणाय धावन्ननवाप्तवैरी भवत्प्रियाङ्क्ष्मां सलिले निमज्य चचार विनिदन् गदावान् ततो जलेशा सदृशं भवन्तं निशम्य बभ्राम गवेशयंस्त्वां भक्तैकदृष्ट्यः सकृपानिधे त्वं निरुन्धिरोगान् मरुदालयेश अथ श्रीमन्नारायणीये वैकुण्ठप्रवेशवर्णनं जय विजयशापवर्णनं हिरण्यकशिपु हिरण्याक्षोत्पत्तिवर्णनञ्चेति नारायणाखिलगुरो भगवन्नमस्ते नारायणाखिलगुरो भगवन्नमस्ते अथ दशमं दशकं वराहावतारवर्णनं भूम्युद्धरणवर्णनं च स्वायम्भुवो मनुरथो जनसर्गशीलः दृष्ट्वा महीमसमये सलिले निमग्नां सृष्टारमापशरणं भवदङ्घ्रिसेवा तृष्टाशयं मुनिजनः सह यत्सत्यलोके कष्टं प्रजा सृजति मय्यव निर्निमग्ना स्थानं सरोज भव कल्पय तत्प्रजानाम् इत्येवमेष कथितो मनुना स्वयंभूः अम्भोरुहाक्ष तव पादयुगौ व्यचिन्तीत् हा हा विभो जलमहन् न पिबं स्फुरस्तात् अद्यापि मज्जति मही किमहं करोमि इत्थं त्वदङ्घ्रियुगलं शरणैयतोत्स्य नासापुटा समभवः शिशुकोलरूपी अङ्गुष्ठमात्रवपुरुत्पतितः पुरस्तात् भूयोऽथ कुम्भिसदृशः समजृम्भस्थास्त्वम् अभ्रे तथा विधमुदीक्ष भवत्मुच्चै
विस्मेरताव विधिरगात् सह सूनुभिस्वैः कोऽसावचिन्त्य महिमा किटिरुत्थितो मे नासापुटात् किमु भवेदजितस्य माया इत्थौ विचिन्तयति धातरि शैलमात्रः सद्यो भवन् किल जगर्जितघोरघोरम् तन्ते निनादमुपकर्ण्य जनस्तपस्थाः सत्तिस् सत्तिस्थिताश्च मुनयो नुनुवुर्भवन्तम् तत्स्तोत्रहर्षुलमनः परिणद्य भूयः तोयाशयौ रसत्वम् ऊर्ध्वप्रसारि परिधूम्रविधूतरोमा प्रोक्षिप्तवालधिरवाङ्मुख घोरघोर्णः दूर्णप्रदीर्णजलदः परिघूर्णदक्ष्णा स्तोतॄन्मुनीन् शिशिरयन् नवतेरिथत्वम् अन्तर्जलन्तदनु सङ्कुलनक्रचक्रम् भ्राम्यत्तिमिङ्गिलकुलङ्कुलशोर्मिमालम् आविश्य भीषणरवेण रसातलस्थान् आकम्पयन् वसुमती मगवेशयस्त्वम् दृष्ट्वाथ दैत्यहतकेन रसातलान्ते सौवेशितं झटिति कूटकिट्टिर्बिभो त्वम् आपातुकान् विगणय्य सुरारिखेटान् दंष्ट्राकुरेण वसुधामदधात् सलीलम् अभ्युद्धरन्नथ धरान् दशनाग्रलग्नामुस्ताङ्कुराङ्कित इवाधिक पीवरात्मा उद्धूतघोरसलिलाज्जलधेरुदञ्चन् क्रीडावराह वपुरीश्वर पाहि रोगात् इति श्रीमन्नारायणीये वराहावतारवर्णनं भूम्युद्धरणवर्णनं चेति नारायणाखिलगुरो भगवन्नमस्ते नारायणाखिलगुरो भगवन्नमस्ते। अथ त्रयोदशं दशकं हिरण्याक्षवधवर्णनम् हिरण्याक्षन्तावद्वरदभवदन्वेषणपरं चरन्तं सावर्ते पयसि निजजङ्घापरिमिते भवद्भक्तो गत्वा कपटपटुधीर्नारदमुनिः शनैरुचे नन्दन् दनुजमपि निन्दंस्तव बलम् समायावी विष्णुर्हरति भवदीर्यां वसुमतीं प्रभो कष्टं कष्टं किमिदमिति देनाभिगदितः नदन् क्वासौ क्वासा विदितमुनिना दर्शितपथः भवन्तं सम्प्राप धरणिधरमुद्यन्तमुदकात् अहो आरण्योऽयं मृग इति हसन्तं बहुतरैः दुरुक्तैर्विद्यन्तं दितिसुतमवज्ञाय भगवन् महीं दृष्ट्वा दंष्ट्राशि शिरसि चकितां स्वेन महसा पयोधावाधाय प्रसभमुद्युक्थ मृध विधौ गदापाणौ दैत्ये त्वमपि हि गृहीणोत् तो न दत्तगदः नियुद्धेन क्रीडन् घटघटरवोद्घुष्ट वियता रणालोकौत्सुक्यात् मिलति सुरसङ्घे द्रुतममुं निरुन्ध्या सन्ध्यातः प्रथममिति धात्रा जगदिशे गदोन्मर्दे तस्मिंस्तव खलु गदायान्दिति भुवः गदाघातात् भूमौ झटिति पतिता यामहः भोः
मृदुस्मेरास्यस्त्वन्दनुजकुलनिर्मूलनचणं महाचक्रं स्मृत्वा करभुवि दधानो रुरुचिषे ततः शूलङ्कालप्रतिमरुतदैत्ये विसृजति त्वया छिन्दत्येन करकलितचक्रप्रहरणात् समारुष्टो मुष्ट्या स खलु विदुतं समतनोत् गलन्माये मायास्त्वयि किल जगन्मोहनकरीः भवच्चक्रज्योतिष्कणलवनिपातेन विदुते ततो मायाचक्रे विततघनरोषान्धमनसं गरिष्ठाभिर्मुष्टिप्रहृतिभिरभिघ्नन्तमसुरम् स्वपादाङ्घुष्टेन श्रवणं पदमूले निरवधिः महाकायः सोऽयन्तव चरणपातप्रमथितः गलद्रक्तो वक्त्रादपतदृशिभिश्लाघितहतिः तदा त्वामुद्दामप्रमदभरविद्योति मुनीन्द्रासान्द्राभिस्तुतिभिरनुवन्नध्वरतनुं त्वचिच्छन्दो रोमस्वपि कुशगणश्चक्षुषि धृतः चतुर्होतारोङ्घ्रौ सृगपि वदने चोदर इडा ग्रहाजिह्वायान्ते परपुरुषकर्णे च चमसाः विभो सोमो वीर्यौ वरदगलदेशेऽप्युपसदः मुनीन्द्रैरित्यादिस्तवनमुखरैर्मोदितमनाः महीयस्या मूर्त्या विमलतरकीर्त्या च विलसन् स्वधिष्ण्यं सम्प्राप्तः सुखरसविहारी मधुरिपो निरुन्ध्यारोगं मे सकलमपि वातालयपते इति श्रीमन्नारायणीये हिरण्याक्षवदवर्णनं नाम त्रयोदशं दशकं समाप्तं नारायणाखिलगुरो भगवन्नमस्ते नारायणाखिलगुरो भगवन्नमस्ते अथ चतुर्थं दशकं कपिलोपाख्यानम् समनुस्मृततावकाङ्घ्रियुग्मः समनुः पङ्कजसम्भवाङ्गजन्म निजमन्तरमन्तराय हीनं चरितन्ते कथयन् सुखन्निनाय समये खलु तत्र कर्दमाख्यः द्रुहिणच्छाय भवस्त्वदीयवाचा धृतसर्गरसो निसर्गरम्यम् भगवंस्त्वामयुतं समासिषेवे गरुडोपरि कालमेघकम्रं विलसत्केलिसरोजपाणिपद्मं हसितोल्लसिताननौ विभो त्वं वपुराविष्कुरुषे स्म कर्दमाया स्तुवते पुलकावृतायस्तस्मै मुनिपुत्रीन्दयितान्न वापि पुत्रीः कपिलञ्च सुतं स्वमेव पश्चात् स्वगतिं चाप्यनुगृह्य निर्गतो भूः समनुष्यतरूपया महिष्या गुणवत्या सुतया च देवहूत्या भवदीरिति नारदोऽपि दिष्टः समगात्कर्दममागतिप्रतीक्षम् मनुनोपहृताञ्च देवहूतिं तरुणीरत्नमवाप्य कर्दमोऽसौ भवदर्चन निर्वृतोऽपि तस्यां दृढशुश्रूषणया दधौ प्रसादम् स्वपुनस्तदुपासनप्रभावात् दयिता कामकृते विमाने वनिताकुलसङ्कुलो नवात्मा व्यहरद्देव पथेषु देवहूत्या
शतवर्षमथौ व्यतीत्य सोऽयं नवकन्यास्वं समवाप्य धन्यरूपाः वनयानसमुद्यतोऽपि कान्ताहितकृत्वज्जननोत्सुकोऽन्यवात्सीत् निजभर्तुरगिरा भवन्निषेवा निरतायामथ देवदेवहूत्याम् कपिलस्त्वमज्जायथा जनानां प्रथयिष्यन् परमात्मतत्त्वविद्यां वनमेयुषि कर्दमे प्रसन्ने मत सर्वस्वमुपादिशन् जनन्यै कपिलात्मकवायुमन्दिरेश त्वरितं त्वं परिपाहि मां गदौघात् इति श्रीमन्नारायणीये कपिलोपाख्यानन्नाम चतुर्दशं दशकं समाप्तं। नारायणाखिलगुरो भगवन्नमस्ते। नारायणाखिलगुरो भगवन्नमस्ते। अथ पञ्चदशं दशकं कपिलोपदेशः। मतिरिह गुणसक्ता बन्धकृत्तेष्वसक्ता त्वमृतकृदुप्रवृन्धे भक्तियोगस्तु सक्तिं महदनुगमलभ्या भक्तिरेवात्र साध्या कपिलतनुतित्वं देवहूत्यै नगादीः प्रकृतिमहदहङ्काराश्च मात्राश्च भूतान्यपि हृदिपि दशाक्षी पूरुषौ पञ्चविंशः इति विदितविभागो मुच्यते सौ प्रकृत्या कपिलतनुतित्वं देवहूत्यै नगादीः प्रकृतिगतगुणौघे नाज्यते पूरुषोऽयं यदि तु सजति तस्यान्तद्गुणास्तं भजेरन् मदनुभजन तत्त्वालोचनैः साप्य पेयात् कपिलतनुतित्वं देवहूत्यै नगादीः विमलमतिरुपातैरासनाद्यैर्मदङ्कं गरुडसमधिरूढं दिव्यभूषायुधाङ्कं रुचितुलिततमालं शीलयेतानुवेलं कपिलतनुतित्वं देवहूत्यै नगादीः मम गुणगणलीला कर्णनैः कीर्तनाद्यैः मैसुरसरिद्भोगप्रख्य चित्तानुवृत्तिः भवति परमभक्तिः सा हि मृत्योर्विजेत्री कपिलतनुतित्वं देवहूत्यै नगादीः अहः बहुलहिंसा सञ्चितार्थैः कुटुम्बं प्रतिदिनमनुपुष्णन् स्त्रीजितो बाललाली विशतिः गृहसक्तो यातनामय्यभक्तः कपिलतनुतित्वं देवहूत्यै नगादीः युवति जठरखिन्नो जातबोधोऽप्यकाण्डे प्रसवगलितबोधः पीडयोल्लङ्घ्य बाल्यं पुनरपि बत मुह्यत्येव तारुण्यकाले कपिलतनुतित्वं देवहूत्यै नगादीः पितृसुरगणयाजी धार्मिको यो गृहस्थः स च निपतति काले दक्षिणाधोऽपि गामी मयि निहितमकामं कर्म तु दत्पथार्थं कपिलतनुतित्वं देवहूत्यै नगादीः इति सुविदितवेद्यान् देवहे देवहूतिं कृतनुतिमनुगृह्य त्वङ्गतो योगिसङ्घैः विमलमतिरथासौ भक्तियोगेन मुक्ता त्वमपि जनहितार्थौ वर्तसे प्रागुदीच्यां परम किमु बहुक्त्या त्वत्पदाम्भोजभक्तिं सकलभयविनेत्रीं सर्वकामोपनेत्रीं वदसि खलु दृढं त्वं तद्विधूया मयान्मे
गुरुपवनपुरे पुरेशत्वय्युपाधत्स्व भक्तिम् इति श्रीमन्नारायणीये कपिलोपदेशनाम पञ्चदशं दशकं समाप्तं। नारायणाखिलगुरो भगवन्नमस्ते। नारायणाखिलगुरो भगवन्नमस्ते।